कथाभिः प्रतिमानीतिः अस्मान् बोधयति स कथयति हितं मनोहारित दुर्लभं सर्वेपि कामयन्ते हो अस्मभ्यं किञ्चित् हितमुच्यताम् यदि हितकथनावसरे अपक्षमस्माभिरुच्यते चेत् तत्तु ते न शोभमिच्छन्ति एतादृशानि वचांसि नाहमाकर्णयितुमिच्छामि अनन्तरं हितमपेक्षसे सत्यं हितमेव बोधनीयम् अपक्षन्तेन बोधनीयम् तत् कथं सम्भवति हितं मनोहारितदुर्लभं वचः अतः यद्यात्मनः हितमपेक्ष्यते तर्हि यद्यपि तव तत् कटु स्यात् तथापि तत् स्वीकर्तव्यम् एवमेव अस्माकं काव्येषु बह्व्यः नीतिः वयमुपलभामहे यासाम् आकलनेन यासाम् आचरणेन अस्माकं जीवनं सफलं स्यात् अस्माभिः जीवने विशिष्टं सुखम् अनुभूयेत अत्रैव परत्रापि यः खलु आत्मनः जीवनं न्यायेन धर्मेण च अनपेतं यापयेत् सः इहैव न परत्रापि सुखं प्राप्नुयात् अतः वयम् इह परत्र सुखमपेक्षामहे यतो वयम् आस्तिकाः पुनरप्यस्माकं जन्म अस्ति तत्रापि अस्माकं सुखदुःखे भविष्यतः इत्यस्माकमस्ति श्रद्धा अतः आगामिन्यपि जन्मनि यथा वा वयं सुखिन एव स्याम तदर्थं यदि प्रयत्नः कर्तव्यः तर्हि अधुनैव अस्माभिः श्रेयस्साधनमनुष्ठेयम् तेनैव इहेव अमुत्रापि सुखमस्माभिः अवाप्तुं शक्येत अतः काव्यानि वा भवन्तु दर्शनानि वा भवन्तु सर्वाणि इमानि मनुजस्य श्रेयस्साधनम् अवबोधयितुमेव प्रवृत्तानीति कृत्वा इमानि सम्यगभ्यस्य श्रेयस्साधनमवबुध्य तथैव आचर्य कृतकृत्या वयं भवेम इत्येव अस्माकम् अभिप्रायो वर्तते तदर्थम् एतादृश शास्त्रप्रचार उद्देश्येन प्रवर्तितः अयं परिसरः विशिष्टाम् अभिवृद्धिम् अवाप्नोति इति नितरां तुष्यामः अत्र प्राचार्यः अध्यापकाः सर्वेपि नितराम् उत्साहवन्तो वर्तन्ते विद्यार्थिनोऽपि अस्माभिः अत्र ज्ञानार्जनार्थं समायातं जगत्थं वयमत्र आगताः स्मः तद् अस्माभिः अवश्यं सम्पादनीयम् इत्यस्मिन् विषयेपि बद्धादराः सन्ति अत एव अयं परिसरः प्रगतिपथे प्रचलतीति कस्को न मोदेत तादृशम् इमं परिसरम् आगत्य कुलपतयः अत्रत्यान् सर्वानपि अधान्वन् वयमपि पूर्वेभ्यः तान् दृष्ट्वा इतरान् प्रामोदामहि भगवान् चन्द्रमौळीश्वरः भगवती शारदाम्बा च तेभ्यः श्रेयःपरम्पराः अनुगृह्णीताम् अयं च परिसरः इत्थमेव शीतपक्षशीतांशुवत् समेधताम् अत्रत्याः प्राचार्याः अध्यापकाः विद्यार्थिनश्च स्वश्रेयसपरम्पराः प्राप्नुयासुः इत्युक्त्वा भगवन्तं पुनरपि भवतां सर्वेषां श्रेयसे सम्प्रार्थ्य भाषणमिदम् अत्र उपसंहरामि।
पार्वतीपतये हर हर महादेव। कीर्तनैः अनुगृहीताः वयम् एषः कार्यक्रमः